ब्रह्मा गायत्री तिष्ठो जगद्यानष्टो पङ्क्त्याशः निहत स्नेहा सुजीभिः साम्यन्तद्वधिपदा दासगस्पदा श्रीपदा दासगणपदाः विछन्दा दासगछन्दाः सुजीभिः साम्यन्तद्वासस्तोमाः सह छन्दस आवृता सप्रमादिकयः सप्तदेव्याः पूर्वे घाम्बन्ता धीरान्वान् वीरेरभ्यो नरस्मिन् जजाग्रतो दूरमुदयति दैवन्ततु सुतशतदैवैति दूरङ्गमन् ज्योतिरेकन्दन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपशो महे कृणो जनेन कृण्वन्ति विदधे गुरीरा तदपूर्वं दक्षमन्तः प्रजानन्दन्मे मनः शिवसङ्कल्पमतो तत्प्रज्ञानमुददेतो तदिज्योतिरन्तरमृतं यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु धीरेणम्भूतं भुवनं भैकपरिगृहीतममृतेन सर्वं जेन जगन्स्थायते सतहोता तन्मे मनः शिवसङ्कल्प यस्मिन् दिशः सामजतो भुङ्ि तस्मिन् प्रतिष्ठिता रत्नाभाविवाराः जिष्णुशितगुं सर्वमोदं रजा तन्मे मनः शिवसङ्कल्पमस्तु सुखारतिर्स्वानिव जन्मानुज्ञाने नीयते भीषुभिर्वाजिन इव रत्प्रतिष्ठाञ्जनधिरत् तन्मे मनः शिवसङ्कल्पमस्तु हरिः ओम सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपाद स भूमिगुं सर्वतः स्पृशात्